मूर्तिस्तोत्रं शान्तिपाठः ॐ यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तं ह देवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये ध्यानम् ॐ मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षिष्टान्ते वसदृशिगणैरावृतं ब्रह्मनिष्टैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपं स्वात्मा उदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीसं दक्षिणामूर्तिदेवम् जननमरणदुःखचेदक्षं नमामि चित्रं वटतरोर्मूले वृद्धाः शिष्या गुरुर्युवा गुरोस्तु मौनव्याख्यानं शिष्यास्तु छिन्नसंशयाः निधये सर्वविद्यानां भिषजे भवरोगिणाम् गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर गुरुर्देवो साक्षात् परं ब्रह्मा तस्मै श्रीगुरवे नमः इत्कणाय महेशाय सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुराज्ञेति मूर्तिभेदविभागिने दक्षेना दक्षिणामूर्तये नमः अङ्गुष्ठतर्जनीयोगमुद्रव्याजेन योगिनां श्रुत्यर्थं ब्रह्मजीवैक्यं दर्शयन् गता शिवः ॐ शान्तिः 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 विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायाया बहिरिवोद्भूतं यथा निया यः साक्षात् कुरुत्वे प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये यस्वैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते वेदवचसायो तत्त्वमसीतिवेदवचसा यो बोधयत्याश्रितान् यस्साक्षात्करणाद्भवेन्न पुरना वृत्तिर्भवाम्भोनिदौ तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये नानाचिद्रघटोदरस्थितामहादीपप्रभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्ये तत्समस्तं जगत् तस्मै श्रीगुरु ये न इदं श्रीदक्षिणामूर्तये अहं प्राणमपिन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्दजडोपमान्त्यहमिति भ्रान्ता भृसंवादिनः मायासे िविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृश माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूः पुमान् प्रागस्वाप्यमिति प्रबोधसमये यः पत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्यादिप्यपि जगद्रादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः तं सदा स्वात्मानं प्रकटीकरोति भजतां यो भद्रया मुद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्यामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रतिवाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये भांस्य सलो हि मांसुः पुमान् इत्याभाति चराचरात्मकमिदं यस्त्यैव मूर्त्यस्तकं नान्यत्किञ्चन ना विद्यते विमृशतां यस्मात् परस्माद्विवाह तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फटिकीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात्तदर्थमननाद्वाना च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादि स्वरत्वं स्वतः सिद्धेतत् पुनरष्टधा परिणतं जैश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्